श्रावण मास पौर्णमासी श्री विष्णु अष्टोत्तर शतनाम सुख शांति लक्ष्मी प्राप्ति संतान सुख प्राप्ति पितृ मुक्ति हेतु। ओम वासुदेवां ऋषिकेशां वामनं जलसायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं नृसिंहं नरकण्टकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजव्यव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभजनं गोवर्धनोद्धारं देवं भूधरं भुवनेश्वरम् वेतरं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञानं त्रिमूर्तिनन्दकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दामोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुनन्दनं वासुदेवजं हिरण्यवेदसं दीप्तं पुराणं पुरुषोत्तमम् सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं शोभ्ययुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमललक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानकोष्ठमचलं ज्ञानदं परमं प्रभुम् योगीशं योगनिशानन्तं योगीसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नमस्तं देव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्वामी कन्यादानशतानि च गावं लक्षसहस्राणि मुक्तिं भागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णुअष्टोत्तरशतनामस्तोत्रम् ॐ वासुदेवां ऋषिकेशां वामनं जलसायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं नृसिंहं नरकण्टकम्
अव्यक्तं शाश्वतं विष्णुमनन्तमजव्यव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभजनम् गोवर्धनोद्धारं देवं भूधरं भुवनेश्वरम् वेतरं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससाम् त्रिविक्रमं त्रिकालज्ञानं त्रिमूर्तिनन्दकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दामोपेतं केशवं केशिसूदनाम् वरेण्यं वरदं विष्णुनन्दनं वासुदेवजा हिरण्यवेदसं दीप्तं पुराणं पुरुषोत्तमम् सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशं शोभ्ययुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमललक्षणाम् ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानकोष्ठमचलं ज्ञानदं परमं प्रभुम् योगीशं योगनिशानन्तं योगीसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नमस्तं देव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनम् यः पठेत प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च गावं लक्षसहस्राणि मुक्तिं भागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णुअष्टोत्तरशतनामस्तोत्रम् ॐ वासुदेवां ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं नृसिंहं नरकण्टकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजव्यव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभजनम् गोवर्धनोद्धारं देवं भूधरं भुवनेश्वरम् वेतरं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम्
वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससां त्रिविक्रमं त्रिकालज्ञानं त्रिमूर्तिनन्दकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दमोदरं दमोपेतं केशवं केशिसूदनाम् वरेण्यं वरदं विष्णु नन्ददं वासुदेवजा हिरण्यवेदसं दीप्तं पुरारं पुरुषोत्तमा सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशां शोभ्ययुतसमप्रभां मेघश्यामं चतुर्बाहुं कुशलं कमललक्षणां ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थिताम् सर्वज्ञं सर्वभूपस्थं सर्वेषां सर्वतोमुखं ज्ञानकोष्ठमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिशानन्तं योगीसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नमस्तं देव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनम् यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च गावं लक्षसहस्राणि मुक्तिं भागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णुअष्टोत्तरशतनामस्तोत्रम् ॐ वासुदेवां ऋषिकेशां वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं नृसिंहं नरकण्टकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजव्यव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभजनं गोवर्धनोद्धारं देवं भूधरं भुवनेश्वरम् वेतरं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससां त्रिविक्रमं त्रिकालज्ञानं त्रिमूर्तिनन्दकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम्
दमोदरं दमोपेतं केशवं केशिसूदनाम् वरेण्यं वरदं विष्णु नन्ददं वासुदेवजा हिरण्यवेदसं दीप्तं पुरारं पुरुषोत्तमा सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशं सूर्ययुतसमप्रभम् मेघश्यामं चतुर्बाहुं कुशलं कमललक्षणाम् ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितम् सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखम् ज्ञानकोष्ठमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिशानन्तं योगीसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नमस्तं देव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनम् यः पठेत प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायणसहस्वामी कन्यादानशतानि च गावं लक्षसहस्वामी मुक्तिं भागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णुअष्टोत्तरशतनामस्तोत्रम् ॐ वासुदेवां ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं नृसिंहं नरकण्टकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजव्यव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभजनं गोवर्धनोद्धारं देवं भूधरं भुवनेश्वरम् वेतरं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससाम् त्रिविक्रमं त्रिकालज्ञानं त्रिमूर्तिनन्दकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दमोदरं दमोपेतं केशवं केशिसूदनाम् वरेण्यं वरदं विष्णु नन्ददं वासुदेवजा हिरण्यवेदसं दीप्तं पुरारं पुरुषोत्तमा सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशं सूर्ययुतसमप्रभम्
मेघश्यामं चतुर्बाहुं कुशलं कमललक्षणां ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानकोष्ठमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिशानन्तं योगीसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नमस्तं देव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनम् यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्वामी कन्यादानशतानि च गावं लक्षसहस्वामी मुक्तिं भागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णुअष्टोत्तरशतनामस्तोत्रम् ॐ वासुदेवां ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं नृसिंहं नरकण्टकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजव्यव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभजनम् गोवर्धनोद्धारं देवं भूधरं भुवनेश्वरम् वेतरं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञानं त्रिमूर्तिनन्दकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दामोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुनन्दनं वासुदेवजम् हिरण्यवेदसं दीप्तं पुराणं पुरुषोत्तमम् सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशं शोभ्ययुतसमप्रभम् मेघश्यामं चतुर्बाहुं कुशलं कमललक्षणां ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानकोष्ठमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिशानन्तं योगीसंयोगरूपिणम्
ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नमस्तं देव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनम् यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च गावं लक्षसहस्राणि मुक्तिं भागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णुअष्टोत्तरशतनामस्तोत्रम् ॐ वासुदेवां ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं नृसिंहं नरकण्टकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजव्यव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभजनं गोवर्धनोद्धारं देवं भूधरं भुवनेश्वरम् वेतरं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञानं त्रिमूर्तिनन्दकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दामोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुनन्दनं वासुदेवजं हिरण्यवेदसं दीप्तं पुराणं पुरुषोत्तमम् सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं शोभ्ययुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमललक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखं ज्ञानकोष्ठमचलं ज्ञानदं परमं प्रभुम् योगीशं योगनिशानन्तं योगीसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नमस्तं देव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात्
चन्द्वायमसः स्वामी कन्यादानशतानि च गावं लक्षसः स्वामी मुक्तिं भागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णुअष्टोत्तरशतनामस्तोत्रम् ॐ वासुदेवां ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजम् वराहं पुण्डरीकाक्षं नृसिंहं नरकण्टकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजव्यव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभजनम् गोवर्धनोद्धारं देवं भूधरं भुवनेश्वरं वेतरं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससां त्रिविक्रमं त्रिकालज्ञानं त्रिमूर्तिनन्दकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दमोदरं दमोपेतं केशवं केशिसूदनां वरेण्यं वरदं विष्णुनन्ददं वासुदेवजम् हिरण्यवेदसं दीप्तं पुराणं पुरुषोत्तमम् सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशं शोभ्ययुतसमप्रभम् मेघश्यामं चतुर्बाहुं कुशलं कमललक्षणां ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेषां सर्वतोमुखम् ज्ञानकोष्ठमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिशानन्तं योगीसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नमस्तं देव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्वायमसः स्वामी कन्यादानशतानि च गावं लक्षसः स्वामी मुक्तिं भागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णुअष्टोत्तरशतनामस्तोत्रम्।